ॐ मा कृष्णेन रजसा वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्न सूर्याय नमः। ॐ भीमन् देवा असपत्नघो सोमध्वम् महते शत्राय महते ज्येष्ठ्याय महते जानराज्यायेन्द्रस्येन्द्रियाय इमम मुख्यपुत्रममुख्यै पुत्रमस्यै वेश एकवो मे राजा सोमोऽस्माकम् ब्राह्मणानाघुराजा चन्द्राय नमः। ॐ अग्निर्मूर्धा देवाः ककुत्पतेः प्रीत। ॐ मा कृष्णेन रजसा वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्न सूर्याय नमः। ॐ भीमन् देवा असपत्नघो सोमध्वम् महते शत्राय महते ज्येष्ठ्याय महते जानराज्यायेन्द्रस्येन्द्रियाय इमम मुख्यपुत्रममुख्यै पुत्रमस्यै वेश एकवो मे राजा सोमोऽस्माकम् ब्राह्मणानाघुराजा चन्द्राय नमः। ॐ अग्निर्मूर्धा देवाः ककुत्पतेः प्रीत।